भृङ्गीच्छानटनोत्कटः करिमदग्राही स्फुरन्माधवा। आह्लादो नादयुतो महासितवपुः पञ्चैषु नाथादृतः। सत्पक्षः सुमनो वनेषु स पुनः साक्षान् मदीये मनो। राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः। कारुण्यामृतवर्षिणं गणविपद्भीष्मच्छिदाकर्मटम् विद्यासस्य फलोदयाय सुमनः संसेव्य मिच्छाकृतिं। नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलं शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः। आकाशेन शिखी समस्तफणिनां नेत्राकलापीनता अनुग्राही प्रणवोपदेशनिनदैः केकीति योगीयते। श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे। सन्ध्याघर्मदिनात्ययो हरिकरा घातप्रभूतानक भानो वारिदगर्जितं दिविशदां दृष्टिच्छटा चञ्चला। भक्तानां परितोषबाष्पविततिर्वृष्टिर्मयूरी शिवा यस्मिन्मुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे। आध्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगत संरक्षणोद्योगिने। ध्येयाय किल योगिभिः सुरगणैर्गेयाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जटिने सेयं नतिः शम्भवे। नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये। माया सृष्टजगत्त्रयाय सकलां नायान्त सञ्चारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नतिः शम्भवे। नित्यं स्वोदरपोषणाय सकला नोद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो। मज्जन्मान्तरपुण्यपाकबलतस्त्वं शर्वः सर्वान्तरः तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम्। एको वारिजबान्धवक्षितिनभो व्याप्तं तमोमण्डलं भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः। वेद्यः किं न भवस्य हो घनतरं कीदृग्भवेन्मत्तमा सत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव। हंसपद्भवनं समिच्छति यथा नीलाम्बुधं चातकः कोखकोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा। चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो। गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। रोदस्थो यहृतश्रमेण पथिकः छायं तरोधृष्टितो भीतस्वस्थगृहं गृहस्थमतिथिर्दीनप्रभुं धार्मिकम्। दीपं सन्तमसाकुलश्च शिखिनं शीथावृतस्थं तथा चेतः सर्वभयापहं व्रजसुखं शम्भो पदाम्भोरुहम्।